अथ 65तमः सर्गः। स तथोक्तस्तु निर्भर्त्स्य कुम्भकर्णो महोदरम् अब्रवीद्राक्षसश्रेष्ठम् भ्रातरम् रावणम् ततः। सोऽहम् तव भयम् घोरम् वधात्तस्य दुरात्मनः। रामस्याद्य प्रमार्जामि निर्वैरो हि सुखी भव। गर्जन्ति न वृथा शूरा निर्जला इव तोयदाः। पश्य सम्पद्यमानम् तु गर्जितम् युधि कर्मणा। न मर्शयन्ति चात्मानम् सम्भावयितुमात्मना। अदर्शयित्वा शूरास्तु कर्म कुर्वन्ति दुष्करम्। विक्लवानाम् ह्यबुद्धीनाम् राज्ञाम् पण्डितमानिनाम्। रोचते त्वद्वचो नित्यम् कथ्यमानम् महोदर। युद्धे का पुरुषैर्नित्यम् भवद्भिः प्रियवादिभिः। राजानमनुगच्छद्भिः सर्वम् कृत्यम् विनाशितम्। राजशेषा कृता लङ्का क्षीणः कोशो बलम् हतम्। राजानमिममासाद्य सुहृच्चिह्नममित्रकम्। एष निर्याम्यहम् युद्धमुद्यतः शत्रुनिर्जये। दुर्नयम् भवतामद्य समीकर्तुम् महाहवे। एवमुक्तवतो वाक्यम् कुम्भकर्णस्य धीमतः। प्रत्युवाच ततो वाक्यम् प्रहसन् राक्षसाधिपः। महोदरोऽयम् रामात्तु परित्रस्तो न संशयः। न हि रोचयते तात युद्धम् युद्धविशारद। कश्चिन्मे त्वत्समो नास्ति सौहृदेन बलेन च। गच्छ शत्रुवधाय त्वम् कुम्भकर्णजयाय च। शयानः शत्रुनाशार्थम् भवान् सम्बोधितो मया। अयम् हि कालः सुमहान् राक्षसानामरिन्दम। सङ्गच्छ शूलमादाय पाशहस्त इवान्तकः। वानरान् राजपुत्रौ च भक्षयादित्यतेजसौ। समालोक्य तु ते रूपम् विद्रविष्यन्ति वानराः। रामलक्ष्मणयोश्चापि हृदये प्रस्फुटिष्यतः। एवमुक्त्वा महातेजाः कुम्भकर्णम् महाबलम्। पुनर्जातमिवात्मानम् मेने राक्षसपुङ्गवः। कुम्भकर्णबलाभिज्ञो जानंस्तस्य पराक्रमम्। बभूव मुदितो राजा शशाङ्क इव निर्मलः। इत्येवमुक्तः सम्हृष्टो निर्जगाम महाबलः। राज्ञस्तु वचनम् श्रुत्वा योद्धुमुद्युक्तवांस्तदा। आददे निशितम् शूलम् वेगाच्छत्रुनिबर्हणः। सर्वम् कालाय सन्दीप्तम् तप्तकाञ्चनभूषणम्। इन्द्राशनिसमप्रख्यम् वज्रप्रतिमगौरवम्। देवदानवगन्धर्वयक्षपन्नगसूदनम्। रक्तमाल्यमहादामम् स्वतश्चोद्गतपावकम्। आदाय विपुलम् शूलम् शत्रुशोणितरञ्जितम्। कुम्भकर्णो महातेजा रावणम् वाक्यमब्रवीत्। गमिष्याम्यहमेकाकी तिष्ठत्विह बलम् मम। अद्य तान् क्षुधितः क्रुद्धो भक्षयिष्यामि वानरान्। कुम्भकर्णवचः श्रुत्वा रावणो वाक्यमब्रवीत्। सैन्यैः परिवृतो गच्छ शूलमुद्गरपाणिभिः। वानरा हि महात्मानः शूराः सुव्यवसायिनः। एकाकिनम् रमत्तम् वा नयेयुर्दशनैः क्षयम्। तस्मात् परमदुर्धर्षः सैन्यैः परिवृतो व्रज। रक्षसामहितम् सर्वम् शत्रुपक्षम् निषूदय। अथासनात् समुत्पत्य स्रजम् मणिकृतान्तराम्। आपबन्धमहातेजाः कुम्भकर्णस्य रावणः। अङ्गदान्यङ्गुलीवेष्टान् वराण्याभरणानि च। हारम् च शशिसङ्काशमापबन्धमहात्मनः। दिव्यानि च सुगन्धीनि माल्यदामानि रावणः। गात्रेषु सज्जयामास श्रोत्रयोश्चास्य कुण्डले। काञ्चनाङ्गदकेयूरनिष्काभरणभूषितः। कुम्भकर्णो बृहत्कर्णः सुहृतोऽग्निरिवा बभौ। श्रोणीसूत्रेण महता मेचकेन व्यराजत। अमृतोत्पादनेनद्धो भुजङ्गेनेव मन्दरः। स काञ्चनम् भारसहम् निवातम् विद्युत्प्रभम् दीप्तमिवात्मभासा।
आवध्यमानः कवचम् रराज सन्ध्याभ्रसंवीत इवाद्रिराजः सर्वाभरण सर्वाङ्गः शूलपाणिः स राक्षसः त्रिविक्रमकृतोत्साहो नारायण इवा बभौ भ्रातरम् सम्परिष्वज्य कृत्वा चापि प्रदक्षिणम् प्रणम्य शिरसा तस्मै प्रतस्थे स महाबलः तमाशीर्भिः प्रशस्ताभिः प्रेषयामास रावणः शङ्खदुन्दुभिर्निर्घोषैः सैन्यैश्चापि वरायुधैः तम् गजैश्च तुरङ्गैश्च स्यन्दनैश्चाम्बुदस्वनैः अनुजग्मुर्महात्मानो रथिनो रथिनाम्बरम् सर्पैरुष्ट्रैर्खरैश्चैव सिंहद्विपमृगद्विजैः अनुजग्मुश्च तम् घोरम् कुम्भकर्णम् महाबलम् स पुष्पवर्षैरवकीर्यमाणो धृतातपत्रश्रितशूलपाणिः मदोत्कटः शोणितगन्धमत्तो विनिर्ययौ दानवदेव शत्रुः पदातयश्च बहवो महानादा महाबलाः अन्वयूराक्षसा भीमा भीमाक्षाः शस्त्रपाणयः रक्ताक्षाः सुबहुव्यामा नीलाञ्जनचयोपमाः शूलानुद्यम्य खड्गांश्च निशितांश्च परश्वधान् भिन्दिपालांश्च परिघान् गदाश्च मुसलानि च तालस्कन्धांश्च विपुलान् क्षेपणीयान् दुरासदान् अथान्यद्वपुरादाय दारुणम् घोरदर्शनम् निष्पपातमहातेजाः कुम्भकर्णो महाबलः धनुःशतपरीणाहः सषट्शतसमुच्छ्रितः रौद्रः शकटचक्राक्षो महापर्वतसन्निभः सन्निपत्य च रक्षांसि दग्धशैलोपमो महान् कुम्भकर्णो महावक्त्रः प्रहसन्निदमब्रवीत् अद्य वानरमुख्यानाम् तानि यूथानि भागशः निर्दहिष्यामि सङ्क्रुद्धः पतङ्गानिव पावकः नापराध्यन्ति मे कामम् वानरावनचारिणः जातिरस्मद्विधानाम् सा पुरोद्यानविभूषणम् पुररोधस्य मूलम् तु राघवः सह लक्ष्मणः हते तस्मिन् हतम् सर्वम् तम् वधिष्यामि संयुगे एवम् तस्य ब्रुवाणस्य कुम्भकर्णस्य राक्षसाः नादम् चक्रुर्महाघोरम् कम्पयन्त इवार्णवम् तस्य निष्पततस्तूर्णम् कुम्भकर्णस्य धीमतः बभूवुर्घोररूपाणि निमित्तानि समन्ततः उल्काशनियुता मेघा बभूवुर्गर्दभारुणाः ससागरवना चैव वसुधा समकम्पत घोररूपाः शिवानेदुः सज्ज्वालकवलैर्मुखैः मण्डलान्यपसव्यानि बबन्धुश्च विहङ्गमाः निष्पपात च गृध्रोऽस्य शूले वैपथि गच्छतः प्रास्फुरन्नयनम् चास्य सव्यो बाहुरकम्पत निष्पपात तदा चोल्का ज्वलन्ती भीमनिस्वना आदित्यो निष्प्रभश्चासीन्नवाति च सुखोऽनिलः अचिन्तयन्महोत्पातानुदितान् रोमहर्षणान् निर्ययौ कुम्भकर्णस्तु कृतान्तबलचोदितः सलङ्घयित्वा प्राकारम् पद्भ्याम् पर्वतसन्निभः ददर्शाभ्रघनप्रख्यम् वानरानीकमद्भुतम् ते दृष्ट्वा राक्षसश्रेष्ठम् वानराः पर्वतोपमम् वायुनुन्ना इव घना ययुः सर्वादिशस्तदा तद्वानरानीकमतिप्रचण्डम् दिशोद्रवद्भिन्नमिवाभ्रजालम् स कुम्भकर्णः समवेक्ष्य हर्षान्ननाद भूयो घनवद्घनाभः ते तस्य घोरम् निनदम् निशम्य यथा निनादम् दिवि वारिदस्य पेतुर्धरण्याम् बहवः प्लवङ्गा निकृत्तमूला इव शालवृक्षाः विपुलपरिघवान् स कुम्भकर्णो रिपुनिधनाय विनिःसृतो महात्मा कपिगणभयमाददत्सु भीमम् प्रभुरिव किङ्करदण्डवान् युगान्ते इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 65तमः सर्गः।